श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं एकोनचत्वारिंशः सर्गः नाना जातीय संख्यातक कपिबलोत् कामनोतित धूलिपटलेनाकाशं सवितानमारचयन्तः शतबलि प्रमुखाः कीश सैनिकाः समुपेत्य मितः सम्मन्त्रयतो रामं सुग्रीवयोश्चरणौ प्रणेमुः इति ब्रुवाणं सुग्रीवं रामो धर्मभृतां वरः बाहुभ्यां सम्परिष्वज्य प्रत्युवाच कृताञ्जलिं यदिन्द्रो वर्षते वर्षं न च तच्चित्रं भविष्यति आदित्योऽसौ सहस्रांशुः कुर्याद्वितिमिरं नभः चन्द्रमा रजनीं कुर्यात् प्रभया सौम्य निर्मलां त्वद्विदो वा त्वद्विदो वापि मित्राणां प्रीतिं कुर्यात् परन्तप एवं त्वयि न तच्चित्रं भवेद्यः सौम्यशोभनं जानाम्यहं त्वां सुग्रीव सततं प्रियवादिनं त्वत्सनातः सखे सङ्ख्ये जेतास्मि सकला नरीम् असकला नरीन् त्वमेव मे सुहृद् मित्रं साहाय्यं कर्तुमर्हसि जहारात्मविनाशाय मैथिलीं राक्षसाधमः वञ्चयित्वा तु पौलीमीम् अनुग्लानादौ यथा शचीं न चिरात्तं वदिष्यामि रावणं निशितैः शरैः पौलोम्याः पितरं दृप्तं शतक्रतुरिवारिह एतस्मिन्नन्तरे चैव रजसमभिवर्तते रजसमभिवर्तत उष्णातीव्रां सहस्रांशोत् चादयद् गगने प्रभां दिशः पर्याकुलाशासं तमसा तेन दूषिताः चचाल च महीं सर्वा सशैलवनकानना ततो नरेन्द्र सङ्काशैः तीक्ष्णदंष्ट्रैर्महाबलैः कृत्स्ना सञ्चादिता भूमिर् असङ्ख्यैः प्लवङ्गमैः निमेषान्तरमात्रेण ततस्तैर्हर्यूतपैः कोटिशतपरिवारैः वानरैर्हर्यूतपैः नादेयैः पार्वतेयश्च पार्वतेयैश्च सामुद्रैश्च महाबलैः हरिभिर्मेघनिग्नवादैर् अन्यैश्च वनरवासिभिः तरुणादित्यवर्णैश्च शशिघोरैश्च वानरैः पद्मकेसरवर्णैश्च श्वेतैर्हेमकृतालयैः कोटिसहस्रैर्दशभिः श्रीमान् परिवृतस्तदा वीरशतबलिना बलिर्नाम वानरः प्रत्यदृश्यत ततः काञ्चन शैलाभस्ताराया वीर्यवान् पिता अनेकैः बहुसाहस्रैः कोटिभिः प्रत्यदृश्यत तथा परेण कोटीनां सहस्रेण समन्वितः पिता रुमाया सम्प्राप्तः सुग्रीवः वशुरो विभुः पद्मकेसरसङ्काशस्तरुणा तरुणार्कनिबाननः बुद्धिमान् वानरश्रेष्ठः सर्ववानरसत्तमः अनेकैः बहुसाहस्रैः वानराणां समन्वितः पिता हनुमतः श्रीमान् केसरी प्रत्यदृश्यत गोलाङ्गूल महाराजो गवाक्षो भीमविक्रमः मृतकोटिसहस्रेण वानराणामदृश्यत वृक्षाणां भीमवेगानां धूम्रः शत्रुनिबर्हणः वृतः कोटिसहस्राभ्यां द्वाभ्यां समभिवर्तत महाबलनिमैर्घोरैः पनसो नाम यूतपः आजगाम महावीर्यस् तिसृभिः कोटिभिवृतः नीलाञ्जनम् चयाकारो नीलो नामैष यूतपः अदृश्यत महाकायः कोटि
दशभिर्वृतः ततः काञ्चन शैलाभो गवयो नाम यूतपः आजगाम महावीर्यः कोटिभिः पञ्चभिर्वृतः दरीमुखश्च बलवान् यूतपो तदा वृतः कोटिसहस्रेण सुग्रीवं समवस्थितः मैन्दश्च द्विवदश्चैवावपुत्रौ महाबलौ कोटिकोटिसहस्रेण वानराणाम् अदृश्यताम् गजश्च बलवान् वीरान् तिसृभिः कोटिभिर्वृतः आजगाम महातेजा सुग्रीवस्य समीपतः वृक्षराजो महातेजा जाम्बवान् नाम नामतः कोटिभिर्दशभिर्व्याप्तेः सुग्रीवस्य वशे स्थितः रुमणो नाम तेजस्वी विक्रान्तैर्वानरैर्वृतः आगतो बलवान् स्तूर्णं कोटिशतसमावृतः ततः कोटिसहस्राणां सहस्रेण शतेन च पृष्ठतोऽनुगतः प्राप्तो हरिभिर्गन्धमादनः ततः पद्मसहस्रेण वृतः शङ्कुलशतेन च युवराजोऽङ्गदः प्राप्तः पितुस्तुल्यपराक्रमः ततस्ताराद्युतिस्तारो हरिभिर्भीमविक्रमैः पञ्चभिर्हरिकोटिभिर् दूरतः पर्यत दृश्यत इन्द्रजानुकविवीरा कविर्वीरो यूतप प्रत्य दृश्यत एकादशानां कोटीनाम् ईश्वरस्तैश्च संवृतः ततो रम्यस्वनुप्राप्तस्तरुणादित्यसन्निभः अयुतेन हृतश्चैव सहस्रेण शतेन च ततो यूतपतिर्वीरो दुर्मुखो नाम वानरः प्रत्यदृश्यत कोटिभ्यां द्वाभ्यां परिवृतो बली कैलासशिखराकारैर्वानरैर्भीमविक्रमैः वृतकोटिसहस्रेण हनुमान् प्रत्यदृश्यत नलश्चापि महावीर्यः संवृतो द्रुमवासिभिः कोटिशतेन सम्प्राप्तः सहस्रेण शतेन च ततो दुरीमुखः श्रीमान् कोटिभिर्दशभिर्वृतः सम्प्राप्तो अभिनदसन्तस्य सुग्रीवस्य महात्मनः शरभः कुमुदो बह्निर्वानरो रम्भयेव च एते चान्ये च बहवो वानराः कामरूपिणः आवृत्य पृथिवीं सर्वां पर्वतां श्रवणानि च यूतपा समनुप्राप्ता येषां संख्या न विद्यते आगताश्च निविष्टाश्च पृथिव्यां सर्ववानराः आप्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः अभ्यवर्तन्त सुग्रीवं सूर्यमभ्रगणा इव कुर्वाणा बहुशब्दाश्च प्रकृष्टा बाहुशालिनः शिरोभिर्वानरेन्द्राय सुग्रीवाय न्यवेदयन् अपरे वानरश्रेष्ठा सङ्गम्य च यथोचितं सुग्रीवेण समागम्य स्थिता प्राञ्जलयस्तथा सुग्रीवस्त्वरितो रामे सर्वांस्थान् त्वरितांस्तदा निवेदयित्वा धर्मज्ञः स्थियः प्राञ्जलिरब्रवीत् यथा सुखं पर्वतनिर्जरेषु वनेषु सर्वेषु च वानरेन्द्राः निवेशयित्वा विधिवत् बलानि बलं बलज्ञः प्रतिपत्तुमीष्टे इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे एकोनचत्वारिंशः सर्गः।